श्रीमद्वाल्मीकि रामायणम् अयोध्याकाण्डम् एकविंशः सर्गः। तथा तु विलपन्तीं तां कौसल्यां राममातरम् उवाच लक्ष्मणः दीनः तत्कालसदृशं वचः। न रोचते ममापि एतदार्ये यद् राघवः वनं त्यक्त्वा राजश्रियं गच्छेत् स्त्रिया वाक्यवशं गतः। विपरीतश्च वृद्धश्च विषयैश्च प्रदर्शितः नृपः किम् इव न ब्रूयात् चोद्यमानः स मन्मथः। न अस्यापराधं पश्यामि नापि दोषं तदाविधं येन निर्वास्यते राष्ट्रात् वनवासाय राघवः। न तं पश्यामि अहं लोके परोक्षम् अपि यो नरः मित्रः अपि निरस्तः अपि यो अस्य दोषम् उदाहरेत्। देवकल्पं रुजं दान्तं रिपूणामपि वत्सलम् अवेक्षमाणः को धर्मं त्यजेत् पुत्रम् अकारणात्। तदिदं वचनं राज्ञः पुनर्बाल्यम् उपेयुषः। पुत्रः कः हृदये कुर्यात् राजवृत्तम् अनुस्मरन् यावदेव न जानाति कश्चित् अर्थम् इमं नरः तावदेव मया सार्धम् आत्मस्थं कुरु शासनं। मया पार्श्वे स धनुषा तव गुप्तस्य राघव कः समर्थो अधिकं कर्तुं कृतान्तस्य इव तिष्ठतः। निर्मनुष्याम् इमां सर्वाम् अयोध्यां मनुजर्षभ करिष्यामि शरैः तीक्ष्णैः यदि स्थास्यति विप्रिये। भरतस्य अथ पक्ष्यः वा यः वा अस्य हितम् इच्छति सर्वान् स्थांश्च वदिष्यामि मृदुर्हि परिभूयते। प्रोत्साहितो अयं कैकेय्या सन्तुष्टः यदि नः पिता अमित्रभूतः निस्सङ्गं बध्यतामपि गुरोः अपि अविलप्तस्य कार्य अकार्यम् अजानतः उत्पतं प्रतिपन्नस्य कार्यं भवति शासनं। फलं येष किम् आश्रित्य हेतुं वा पुरुषोत्तम दातुमिच्छति कैकेय्यै उपस्थितम् इदं वचः इदं तव त्वया चैव मया चैव कृत्वा वैरम् अनुत्तमम् का अस्य शक्तिः श्रियं दातुं भरताय अरिशासन। अनुरक्तो अस्मि भावेन भ्रातरं देवी तत्त्वतः सत्येन धनुषा चैव दत्तेन इष्टेन ते शपे। दीप्तम् अग्निम् अरण्यं वा यदि रामः प्रवेक्ष्यति प्रविष्टं तत्र मां देवी त्वं पूर्वम् अवधारय। हरामि वीर्यात् दुःखं ते तमः सूर्य इव उदितः। देवी पश्यतु मे वीर्यं राघवश्चैव पश्यतु हनिष्ये पितरं वृद्धं कैकेयी आसक्तमानसं कृपणं च स्थितं बाल्ये वृद्धभावेन गर्हितम्। एतत्तु वचनं श्रुत्वा लक्ष्मणस्य महात्मनः उवाच रामं कौसल्या रुदति शोकलालसा। भ्रातुः ते वदतः पुत्र लक्ष्मणस्य श्रुतं त्वया यद् अत्र अनन्तरं तत्त्वं कुरुष्व यदि रोचते। न च अधर्म्यं वचः श्रुत्वा सपत्न्या मम भाषितं विहाय शोकसन्तप्तां गन्तुम् अर्हसि माम् इतः। धर्मज्ञ इति धर्मिष्ठ धर्मं चरितुमिच्छसि शुश्रूष माम् इहस्तः त्वं चर धर्मम् अनुत्तमं। शुश्रूषुः जननी पुत्र स्वगृहे नियतः वसन् परेण तपसा युक्तः काश्यपः त्रिदिवं गतः। यथा एव राजा पूज्यते गौरवेण तथा हि अहं त्वां स अहं न अनुजानामि न गन्तव्यम् इतः वनं। त्वद्वियोगात् न मे कार्यं जीवितेन सुखेन च त्वया सह मम श्रेयः तृणानाम् अपि भक्षणं। यदि त्वं यास्यसि वनं त्यक्त्वा मां शोकलालसाम् अहं प्रायाम् इह आशिष्ये न च शक्ष्यामि जीवितुं। ततः त्वं प्राप्स्यसे पुत्र निरयं लोकविश्रुतं ब्रह्महत्याम् इव अधर्मात् समुद्रः सरितां पतिः। विलपन्तीं तथा दीनां कौसल्यां जननीं ततः उवाच रामः धर्मात्मा वचनं धर्मसंहितं। नास्ति शक्तिः पितुर्वाक्यं सम् अतिक्रमितुं मम प्रसादये त्वां शिरसा गन्तुमिच्छामि अहं वनं। ऋषिणा च पितुर्वाक्यं कुर्वता वनचारिणा गौः हता जानत अधर्मं खण्डुना च विपश्चिता। अस्माकं तु कुले पूर्वं सगरस्य आज्ञया पितुः खनद्भिः सागरैः भूमिम् अवाप्तः सुमहान् वधः। जामदग्नेयेन रामेण रेणुका जननी स्वयं कृत्ता परशुना अरण्ये पितुः वचनकारणात्। एतैः अन्यैश्च बहुभिः देवी देवसमैः कृतं पितुर्वचनम् अक्लीबं करिष्यामि पितुर्हितं। न खलु एतद् मया एकेन क्रियते पितृशासनम्। एतैः अपि
कृतं देवी ये मया परिकीर्तिताः न अहं धर्मम् अपूर्वं ते प्रतिकूलं प्रवर्तये पूर्वैः अयम् अभिप्रेतः गतः मार्गः अनुगम्यते तद् एतत्तु मया कार्यं क्रियते भुवि न अन्यथा पितुर्हि वचनं कुर्वन् न कश्चित् नाम हीयते ताम् एवमुक्त्वा जननीं लक्ष्मणं पुनरब्रवीत् वाक्यं वाक्यविदां श्रेष्ठः सर्वधनुष्मतां तव लक्ष्मण जानामि मयि स्नेहम् अनुत्तमं विक्रमं चैव सत्त्वं च तेजश्च सुदुरासदं मम मातुः महद्दुःखम् अतुलं शुभलक्षण अभिप्रायं न विज्ञाय सत्यस्य च शमस्य च धर्मो हि परमो लोके धर्मे सत्यं प्रतिष्ठितं धर्मं संश्रितमप्येतत् पितुर्वचनम् उत्तमं संश्रुत्य च पितुर्वाक्यं मातुर्वा ब्राह्मणस्य वा न कर्तव्यं वृथा वीर धर्ममाश्रित्य तिष्ठता सो अहं न शक्ष्यामि पुनर्नियोगम् अतिवर्तितुं पितुर्हि वचनात् वीर कैकेय्या अहं प्रचोदितः तद् एतां विसृज्य अनार्यं शत्रधर्म आश्रितं मतिं धर्मम् आश्रित्य मा तैक्ष्ण्यं मद्बुद्धिः अनुगम्यतां तमेव मुक्त्वा सौहार्दात् भ्रातरं लक्ष्मण अग्रजः उवाच भूयः कौसल्यां प्राञ्जलिः शिरसा नतः अनुमन्यस्व मां देवी गमिष्यन्तम् इतः वनं शापिता असि मम प्राणैः कुरु स्वस्ति अयनानि मे तीर्णप्रतिज्ञश्च वनात् पुनरेष्यामि अहं पुरीं यया तिरिव जाजर्षिः पुरा हित्वा पुनर्दिवं शोकः सन्धार्यतां मातः हृदये साधु माशुचः वनवासात् इह एष्यामि पुनः कृत्वा पितुर्वचः त्वया मया च वैदेह्या लक्ष्मणेन सुमित्रया पितुः नियोगे स्थातव्यं एष धर्मः सनातनः अम्ब संवृत्य संवारान् दुःखं हृदि निगृह्य च वनवासकृता बुद्धिः मम धर्म्य अनुवर्त्यताम् एतद्वचः तस्य निशम्य माता सुधर्म्यम् अव्यग्रम अविक्लवं च मृता इव सज्ञां प्रतिलभ्य देवी समीक्ष्य रामं पुनरिति उवाच यथा एव ते पुत्रपिता तथा अहं गुरुः स्वधर्मेण सुहृत्तया च न त्वाम् अनुजानामि न मां विहाय सुदुःखिताम् अर्हसि पुत्र गन्तुं किं जीवितेन इह विना त्वया मे लोकेन वा किं स्वदया अमृतेन श्रेयः मुहूर्तं तव सन्निधानं मम एव कृष्णात् अपि जीवलोकात् नरैः इव उल्काभिः अप्रोह्यमानः महागजः द्वान्तम् अभिप्रविष्टः भूयः प्रज्ज्वालविलापमेवं निशम्य रामः करुणं जनन्याः स मातरं चैव विसज्ञकल्पाम् आर्थं च सौमित्रम् अभिप्रतप्तं धर्मे स्थितः धर्म्यमुवाच वाक्यं यथा स एव अर्हति तत्र वक्तुम् अहं हिते लक्ष्मण नित्यमेव जानामि भक्तिं च पराक्रमं च मम तु अभिप्रायम् आसन्निरीक्ष्य मात्रा सह अभ्यर्दसि मा सुदुःखं धर्मार्थकामाः खलु जीवलोके समीक्षिता धर्मफल उदयेषु एतत्र सर्वे स्युः असंशयं मे भार्या इव वश्य अभिमता सपुत्रा यस्मिंस्तु सर्वे स्युः असन्निविष्टाः धर्मः यतः स्यात् तद् उपक्रमेत् द्वेष्यः भवति अर्थपरः हि लोके कामात्मता खलु अपि न प्रशस्ता गुरुश्च राजा च पिता च वृद्धः क्रोधात् प्रहर्षात् अथवापि कामात् यद्व्यादिशेत् कार्यम् अवेक्ष्य धर्मं कः तं न कुर्यात् अनृशंसवृत्तिः न तेन शक्नोमि पितुः प्रतिज्ञाम् इमां न कर्तुं सकलां यथावत् स हि आवयोः तात गुरुनिर्नियोगे देव्याश्च भर्ता च स गतिः च धर्मः तस्मिन् पुनर्जीवति धर्मराजे विशेषतः स्वे पति वर्तमाने देवी मया सार्धमितो अभिगच्छेत् कथं स्वित् अन्या विधवा इव नारी सा माम् अनुमन्यस्व वनं व्रजन्तं कुरुष्व नः स्वस्ति अयनानि देवी यथा समाप्ते पुनराव्रजेयं यथा हि सत्येन पुनर्ययातिः यशो हि अहं केवलराज्यकारणात् न पृष्ठतः कर्तुम् अलं महोदयम् अदीर्घकालेन तु देवि जीविते वृणे अवराम् अद्य महीम् अधर्मतः
प्रसादयन् नर वृषभः स मातरं पराक्रमात् जिगमिषुः एव दण्डकान् अथ अनुजं वृषम् अनुशास्य दर्शनं चकारतां हृदि जननीं प्रदक्षिणम्। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे एकविंशः सर्गः। सीतारामाभ्यां नमः। 22 सर्गः। अत तं व्यथया दीनं स विशेषम् अमर्षितं सरोषमिव नागेन्द्रं रोषविस्फारित ईक्षणम् आसाद्य रामः सौमित्रिं सुहृदं भ्रातरं प्रियम् उवाच इदं स दैर्येण धारयन् सत्वम् आत्मवान् निगृह्य रोषं शोकं च धैर्यमाश्रित्य केवलम् अवमानं निरस्य येनं गृहीत्वा हर्षमुत्तमम् उपक्लृप्तं यदेतत् मे अभिषेकार्थम् उत्तमं सर्वं निवर्तय क्षिप्रं कुरु कार्यं निरव्ययं सौमित्रे यः अभिषेकार्थे मम संवारसम्भ्रमः अभिषेकनिवृत्त्यर्थे सः अस्तु संवारसम्भ्रमः यस्या मद अभिषेकार्थे मानसं परितप्यते माता नः स यथा न स्यात् स विशङ्का तथा कुरु तस्याः शङ्कामयं दुःखं मुहूर्तमपि न उत्सहे मनसि प्रतिसंज्ञा संजातं सौमित्रे अहम् उपेक्षितुं न बुद्धिः पूर्वं न अनुबुद्धं स्मरामि इह कदाचन मातॄणां च पितुः वा अहं कृतम् अल्पं च विप्रियं सत्यः सत्याभिसन्धश्च नित्यं सत्यपराक्रमः परलोकभयात् भीतः निर्भयः अस्तु पिता मम तस्यापि हि भवेद् अस्मिन् कर्मणि अप्रतिसंहृते सत्यं न इति मनस्तापः तस्य तापः तपेच्छ माम् अभिषेकविधानं तु तस्मात् संहृत्य लक्ष्मण अन्वेगवाहम् अन्वगेव अहम् इच्छामि वनं गन्तुम् इतः पुरः मम प्रव्रजनात् अद्य कृतकृत्या नृपात्मजा सुतं भरतम् अव्यग्रम् अभिषेच्यतां ततः मयि चीर अजिनदरे जटामण्डलधारिणी गते अरण्यं च कैकेय्या भविष्यति मनस्सुखं बुद्धिः प्रणीता येन इयं मनश्च सुसमाहितं तां नु न अर्हामि संक्लेष्टुं प्रव्रजिष्यामि माचिरं कृतान्त एव सौमित्रे मत्प्रवासने राज्यस्य च वितीर्णस्य पुनरेव निवर्तने कैकेय्याः प्रतिपत्तिः कथं स्यात् मम वेदने यदि तस्या न भावो अयं कृतान्त विगतो भवेत् जानामि हि यथा सौम्य न मातृषु मम अन्तरं भूतपूर्वं विशेषो वा तस्या मयि सुते अपि वा सो अभिषेकनिवृत्त्यर्थैः प्रवासार्थैश्च दुर्वचैः उग्रैः वाक्यैः अहं तस्याः न अन्यत् दैवात् समर्थये कथं प्रकृतिसम्पन्ना राजपुत्री तथा गुणा ब्रूयात् सा प्राकृता इव श्रीमत्पीड्यं भर्तृसन्निधौ यद् अचिन्त्यं तु तद्दैवं भूतेषु अपि न हन्यते व्यक्तं मयि च तस्यां च पतितः हि विपर्ययः कश्च दैवेन सौमित्रे योद्धुमुत्सहते पुमान् यस्य नु ग्रहणं किञ्चित् कर्मणो अन्यत् न दृश्यते सुखदुःखे भयक्रोधौ लाभालाभौ अभवौ यस्य किञ्चित् तथा अभूतं ननु दैवस्य कर्म तत् ऋषयो अपि उग्रतपसः दैवेन प्रचोदिताः उत्सृज्य नियमान् तीव्रान् भ्रश्यन्ते कामं मन्युभिः असङ्कल्पितम् एव इह यद् अकस्मात् प्रवर्तते निवर्तय आरब्धम् आरम्भैः ननु दैवस्य कर्म तत् एतया तत्त्वया बुद्ध्या संस्तभ्य आत्मानमात्मना व्याहते अपि अभिषेके मे परितापः न विद्यते तस्मात् अपरितापः सन् त्वमपि अनुविधाय मां प्रतिसंहारय क्षिप्रम् अभिषेचनिकीं क्रियां येभिः एव घटैः सर्वैः अभिषेचनसंवृतैः मम लक्ष्मण तापस्ये व्रतस्नानं भविष्यति अथवा किं मया एतेन राज्यद्रव्यमयेन तु उद्धृतं मे स्वयं तोयं व्रत आदेशं करिष्यति
मा च लक्ष्मण संतापं कार्षीः लक्ष्म्या विपर्यये राज्यं वा वनवासो महोदयः न लक्ष्मण अस्मिन् मम राज्यविघ्ने माताय वीयसि अभिशङ्कितव्या दैव अभिपन्ना न पिता कथञ्चेत् जानासि दैवं हि तथा प्रभावम्। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 12 सर्गः। सीतारामाभ्यां नमः। 13 सर्गः। इति ब्रुवति रामेदु लक्ष्मणः वाक्षिरा इव ध्यात्वा मद्यं जगाम आशु सहसा दैन्यहर्षयोः तदा तु बुद्ध्वा भ्रुकुटीं भ्रुवोः मध्ये नरशवः निश्वास महासर्पः बिलस्त इव रोषितः तस्य दुष्प्रतिवीक्ष्यं तद् भ्रुकुटीसहितं तदा बभौ क्रुद्धस्य सिंहस्य मुखस्य सदृशं मुखम् अग्रहस्तं विदुन्वंस्तु हस्ति हस्तमिव आत्मनः तिर्यगूर्ध्वं शरीरे च पातयित्वा शिरोदराम् अग्र अक्ष्णा वीक्षमाणस्तु तिर्यग्भ्रातरम् अब्रवीत् अस्थाने सम्भ्रमः यस्य जातो वै सुमहानयं धर्मदोषप्रसङ्गेन लोकस्य अनतिशङ्कया कथं हि एतद् असम्भ्रान्तः त्वद्विदः वक्तुमर्हति यथा हि एवम् अशौण्डीरं शौण्डीरः क्षत्रियऋषभः किं नाम कृपणं दैवम् अशक्तम् अभिशंससि पापयोः ते कथं नाम तयोः शङ्का न विद्यते सन्ति धर्म उपदासक्ता धर्मात्मन् किं न बुध्यसे तयोः सुचरितं स्वार्थं शाठ्यात् परिजिहीषतोः यदि न एवं व्यवसितं स्यात् हि प्रागेव राघव तयोः प्रागेव दत्तश्च स्याद् वरप्रकृतश्च सः लोकविद्विष्टम् आरब्धं त्वद् अन्यस्य अभिषेचनं न उत्सहे सहितुं वीर तत्र मे क्षन्तुमर्हसि येन एवम् आगतात् द्वैधं तव बुद्धिः महामते सः अपि धर्मः मम द्वेष्यः यत्प्रसङ्गात् विमुह्यसि कथं त्वं कर्मणा शक्तः कैकेयी वशवर्तिनः करिष्यसि पितुर्वाक्यम् अधर्मिष्टं विगर्हितं यदयं किल्बिषात् भेदः कृतः अपि एवं न गृह्यते जायते तत्र मे दुःखं धर्मसङ्गश्च गर्हितः तव अयं धर्मसंयोगः लोकस्य अस्य विगर्हितः मनसापि कथं कामं कुर्यात् त्वां कामवृत्तयोः तयोस्तु अहितयोः नित्यं शत्रवः पित्र अभिधानयोः यद्यपि प्रतिपत्तिः ते दैवी चापि तयोः मतं तथापि उपेक्षणीयं ते न मे तदपि रोचते विक्लवः वीर्यहीनः यः स दैवमनुवर्तते वीराः संभावित आत्मानः न दैवं पर्युपासते दैवं पुरुषकारेण यः समर्थः प्रबाधितुं न दैवेन विपन्न अर्थः पुरुषः सः अवसीदति द्रक्षयन्ति तु अद्य दैवस्य पौरुषं पुरुषस्य च दैवमानुषयोः अद्य व्यक्ता व्यक्तिः भविष्यति अद्य मे पौरुषः कथं दैवं द्रक्ष्यन्ति वै जनाः यदा एव यैः दैवात् अहतं ते अद्य दृष्टुं राज्याभिषेचनम् अत्यङ्कुशम् इव उद्धामं गजं जलोद्धतं प्रधावितम् अहं दैवं पौरुषेण निवर्तये लोकपालाः समस्ताः तेन अद्य रामाभिषेचनं न च कृष्णाः त्रयोः लोकाः विहन्युः किं पुनः पिता यैः विवासः तव अरण्ये मितः राजन् समर्थितः अरण्ये ते विवत्स्यन्ति चतुर्दश समाः तथा अहं तद् आशां दक्ष्यामि पितुः तस्याश्च जातव अभिषेकविघातेन पुत्रराज्याय वर्तते मद्बलेन विरुद्धाय न स्यात् दैवबलं तथा प्रभविष्यति दुःखाय यथा उग्रं पौरुषं मम ऊर्ध्वं वर्षसहस्रान्ते प्रजापाल्यम् अनन्तरम् आर्यपुत्राः करिष्यन्ति वनवासं गते त्वयि पूर्वराजश्रीवृत्तया हि वनवासः अभिधीयते प्रजा निक्षिप्य पुत्रेषु पुत्रवत् परिपालने सचेद राजनि अनेकाग्रे राज्य विभ्रमशङ्कया
शङ्कया न एवम् इच्छसि धर्मात्मन् राज्यं राम त्वम् आत्मनि प्रतिजाने च ते वीर मा भूवं वीरलोकभाक् राज्यं च तव रक्षेयम् अहं वेला इव सागरं मङ्गलैः अभिषिञ्चस्व तत्र त्वं व्यापृतः भव अहमेकः महीपालान् अलं वारयितुं बलात् न शोभात् न शोभार्थौ इमौ बाहु न धनुर्भूषणाय मे न असिः बन्धनार्थाय न शराः स्तम्भहेतवः अमित्रमतनार्थाय सर्वम् एतत् चतुष्टयं न च अहं कामये अत्यर्थं यः स्यात् शत्रुः मतो मम असिना तीक्ष्णदारेण विद्युच्छलितवर्चसा प्रगृहीतेन वैशत्रुं वज्रिणं वा न कल्पये खड्ग निष्पिष्टैः गहना दुश्चरा च मे खड्गनिष्पिष्टैः अहना दुश्चरा च मे हस्ति अश्वरथ हस्त ऊरुशिरोभिः भवितामहि खड्गदाराहता मे अद्य दीप्यमाना इव अग्नयः पतिष्यन्ति द्विषो भूमौ मेघा इव स विद्युतः बद्धगोदाङ्गुलित्राणे प्रगृहीतशरासने कथं पुरुषमानी स्यात् पुरुषाणां मयि स्थिते बहुभिः च एकम् अत्यस्यन् एकेन च बहून् जनान् विनियोक्ष्यामि अहं बाणान् नृवाजी गजमर्मसु अद्य मे अस्त्रप्रभावस्य प्रभावः प्रभविष्यति राज्ञश्च अप्रभुतां कर्तुं प्रभुत्वं च तव प्रभो अद्य चन्दनसारस्य केयूर आमोक्षणस्य च वसूनां च विमोक्षस्य सुहृदां पालनस्य च अनुरूपौ इमौ बाहु राम कर्म करिष्यतः अभिषेचन विघ्नस्य कर्तॄणां ते निवारणे ब्रवीहि कोऽद्य एव मया वियुज्यतां तव असुहृत् प्राणयशः सुहृज्जनैः यथा तव इयं वसुधावशा भवेत् तथा एव मांशादि तवास्मि किङ्करः विमृज्य बाष्पं परिसान्त्वय च असकृत् स लक्ष्मणं राघव वंशवर्धनः उवाच पित्रोः वचने व्यवस्थितं निबोध मां एष हि सौम्य सत्पथः इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 13 सर्गः सीतारामाभ्यां नमः। 14 सर्गः तं समीक्ष्य व्यवसितं पितुः निदेशपालने कौसल्या बाष्पसमृद्धा वचः धर्मिष्ठमब्रवीत् अदृष्टदुःखः धर्मात्मा सर्वभूतप्रियं वदः मयि जातः दशरथात् कथम् उञ्चेन वर्तयेत् यस्य भृत्याश्च दासाश्च मृष्टानि अन्नानि भुञ्जते कथं स भोक्ष्यते रामः वने फलमूलानि अयम् कायेत श्रद्धेत श्रुत्वा कस्य वा न भवेद् भयं गुणवान् दयितः राज्ञः काकुत्स्थः यद्विवास्यते नूनं तु बलवान् लोके कृतान्तः सर्वमादिशन् लोके रामाभिरामः त्वं वनं यत्र गमिष्यसि अयं तु माम् आत्मभवः तव अदर्शनमारुतः विलापदुःखसमिदः रुदित अश्रुहुताहुतिः चिन्ताबाष्प महाधूमः तव आगमन चिन्तजः कर्षयित्वा अधिकं पुत्र निःश्वास आयास संभवः त्वया विहीनाम् इह मां शोकाग्निः अतुलो महान् दक्ष्यति यथा कक्ष्यं चित्रभानुः हिम अत्यये कथं हि धेनुः स्वं वत्सं गच्छन्तम् अनुगच्छति अहं त्वाम् अनुगमिष्यामि यत्र वत्स गमिष्यसि यथा निगदितं मात्रा तद्वाक्यं पुरुषर्षभः श्रुत्वा रामः अब्रवीत् वाक्यं नातरं वृषदुःखिता कैकेय्या वञ्चितः राजा मयि च अरण्यमाश्रिते भवत्या च परित्यक्तः न नूनं वर्तयिष्यति भर्तुः किल परित्यागः नृशंसः केवलं स्त्रियाः स भवत्या न कर्तव्यः मनसापि विगर्हितः यावज्जीवति काकुत्स्थः पिता मे जगति पतिः शुश्रूषा क्रियतां तावत् सही धर्मः सनातनः एवमुक्ता तु रामेण कौसल्या शुभदर्शना तथा इति उवाच सुप्रीता राममक्लिष्टकारिणम् एवमुक्तस्तु वचनं रामः धर्मभृताम्बरः भूयः ताम् अब्रवीत् वाक्यं मातरं वृषदुःखिता मया चैव भवत्या च कर्तव्यं वचनं पितुः राजा भर्ता गुरुः श्रेष्ठः सर्वेषाम् ईश्वरः प्रभुः
इमानि तु महारण्ये विहृत्य नवपञ्च च वर्षाणि परमप्रीत्या स्थास्यामि वचने तव एवमुक्त्वा प्रियं पुत्रं बाष्पपूर्ण आनना तदा उवाच परम आर्ता तु कौसल्या सुतवत्सला आसां राम सपत्नीनां वस्तुं मध्येन मे क्षमं नय मामपि काकुस्थ वनं वन्यां मृगीमिव यदि ते गमने बुद्धिः कृता पितः अपेक्षया तां तथा रुदतीं रामः रुदन् वचनमब्रवीत् जीवन्त्या हि स्त्रिया भर्ता दैवतं प्रभुरेव च भवत्या मम चैव अद्य राजा भवति प्रभुः न हि अनाथा वयं राज्ञा लोकनाथेन धीमता भरतश्चापि धर्मात्मा सर्वभूतप्रियं वदः भवतीमनुवर्तेत स हि धर्मर्थः सथा यथा मयि तु निष्क्रान्ते पुत्रशोकेन पार्थिवः श्रमं न अवाप्नुयात् किञ्चित् अप्रमत्ता तथा कुरु दारुणश्चापि अयं शोकः यथा येनं न विनाशयेत् राज्ञः वृद्धस्य सततं हितं चर समाहिता व्रत उपवासनिरता या नारी परमोत्तमा भर्तारं न अनुवर्तेत सा च पापगतिः भवेत् भर्तुः शुश्रूषया नारी लभते स्वर्गम् उत्तमम् अपि या नमस्कारा निवृत्ता देवपूजनात् शुश्रूषामेव कुर्वीत भर्तुः प्रियहिते रता एष धर्मस्त्रिया नित्यः वेदे लोके श्रुतः स्मृतः अग्निकार्येषु च सदा सुमनोभिश्च देवताः पूज्याः ते मत्कृते देवी ब्राह्मणाश्चैव सत्कृताः एवं कालं प्रतीक्षस्व मम आगमनकाङ्क्षिणी नियत आहारा भर्तृशुश्रूषणे रथा प्राप्स्यसे परमं कामं मयि पर्यागते सति यदि धर्मभृतां श्रेष्ठः धारयिष्यति जीवितम् एवमुक्ता तु रामेण बाष्पपर्याकुलेक्षणा कौसल्या पुत्रशोकार्ता रामं वचनमब्रवीत् गमने सुकृतां बुद्धिं न ते शक्नोमि पुत्रक विनिवर्तयितुं वीर नूनं कालः दुरत्ययः गच्छ पुत्र त्वम् एकाग्रः भद्रं ते अस्तु सदा विभो पुनः त्वयि निवृत्ते तु भविष्यामि गतक्लमा प्रत्यागते महाभागे कृतार्थे चरितव्रते पितुः आनृण्यतां प्राप्ते स्वपिष्ये परमं सुखं कृतान्तस्य गतिः पुत्र दुर्विवाभ्या सदा भुवि यः तां संचोदयति मे वच आविद्य राघव गच्छ इदानीं महाबाहो क्षेमेन पुनरागतः नन्दयिष्यसि मां पुत्र साम्ना लक्ष्णेन चारुणा अपि इदानीं स कालः स्यात् वनात् प्रत्यागतं पुनः यत्त्वां पुत्रक पश्येयं जटावल्कलधारिणं तथा हि रामं वनवासनिश्चितं ददश्च देवी परमेण चेतसा उवाच रामं शुभलक्ष्मणं लक्षणं वचः बभूव च स्वस्ति अयन अभिकाङ्क्षिणी इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 24 सर्गः सीतारामाभ्यां नमः। 25 सर्गः सा विनीय तम् आयासम् उपस्पृश्य जलं शुचिः चकार माता रामस्य मङ्गलानि मनस्विनी न शक्यसे वारयितुं गच्छ इदानीं रघुत्तम शीघ्रं च विनिवर्तस्व वर्तस्व च सतां क्रमे यं पालयसि धर्मं त्वं प्रीत्या च नेमेन च स वै राघव शार्दूल धर्मः त्वाम् अभिरक्षतु येभ्यः प्रणमसे पुत्र देवेषु आयतनेषु च ते च त्वाम् अभिरक्षन्तु वने सख महर्षिभिः यानि दत्तानि ते अस्त्राणि विश्वामित्रेण धीमता तानि त्वामभिरक्षन्तु गुणैः समुदितं सदा पितृशुश्रूषया पुत्र मातृशुश्रूषया तथा सत्येन च महाबाहो चिरं जीव अभिरक्षितः समित्कुश पवित्राणि वेद्यश्च आयतनानि च स्तण्डिलानि च विप्राणां शैलाः वृक्षाः क्षुपाग्रहृदाः पतंगाः पन्नगाः सिंहाः त्वां रक्षन्तु नरोत्तम स्वस्ति साध्याश्च विश्वे च मरुतश्च महर्षिभिः स्वस्ति दाता विदाता च स्वस्ति पूषा भगः अर्यमा लोकपालाश्च ते सर्वे वासवप्रमुखाः तथा ऋतवः षट्च ते सर्वे मासाः संवत्सराः क्षपाः दिनानि च मुहूर्ताः च स्वस्ति कुर्वन्तु ते सदा श्रुतिस्मृतिश्च धर्मश्च पातु त्वां पुत्रव सर्वतः स्कन्दश्च भगवान् देवः सोमश्च स बृहस्पतिः सप्तर्षयः नारदश्च ते त्वां गच्छन्तु सर्वतः ते चापि सर्वतः सिद्धाः दिशश्च सद्दिग् ईश्वराः
स दिगीश्वराः स्तुता मया वने तस्मिन् पान्तु त्वां पुत्रनित्यशः शैलाः सर्वे समुद्राश्च राजा वरुण एव च द्यौः अन्तरिक्षं पृथ्वी वायुश्च चराचरः नक्षत्राणि च सर्वाणि ग्रहाश्च सह दैवतैः अहोरात्रे तथा सन्ध्ये पान्तु त्वां वनमाश्रितः ऋतवश्चापि षट् च अन्ये मासाः संवत्सराः तथा कलाश्च काष्ठाश्च तथा तव शर्म दिशन्तु ते महावने अपि चरतः मुनिवेशस्य धीमतः तथा देवाश्च दैत्याश्च भवन्तु सुखदाः सदा राक्षसानां पिशाचानां रौद्राणां क्रूरकर्मणां क्रव्यादानां च सर्वेषां मा भूत्पुत्रक ते भयं प्लवगाः वृश्चिका दंशाः मशकाश्चैव कानने सरीसृपाश्च कीटाश्च मा भूवन् गहने तव महाद्वीपाश्च सिंहाश्च व्याघ्रा ऋक्षाश्च दंष्ट्रिणः महिषाः शृङ्गिनः रौद्राः न ते द्रुह्यन्तु पुत्रक नृमांसभोजनाः रौद्राः ये च अन्ये सर्वजातयः मा च त्वां हिंसिषुः पुत्र मया सम्पूजितास्तु इह आगमाः ते शिवाः सन्तु सिद्ध्यन्तु च पराक्रमाः सर्वसम्पत्तयः राम स्वस्तिवान् गच्छ पुत्रक स्वस्ति ते अस्तु अन्तरिक्षेभ्यः पार्थिवेभ्यः पुनः पुनः सर्वेभ्यश्चैव देवेभ्यः ये च ते परिपन्थिनः शुक्रः सोमश्च सूर्यश्च धनदः यमः तथा पान्तु त्वामर्चिता राम दण्डकारण्यवासिनम् अग्निः वायुः तथा धूमः मन्त्राश्च ऋषिमुखच्युताः उपस्पर्शन् काले तो पान्तु त्वां रघुनन्दन सर्वलोकप्रभुः ब्रह्मा भूतकर्तृ तथा ऋषयः ये च शेषाः सुराः ते तु रक्षन्तु वनवासिनम् इति माल्यैः सुरगणान् गन्धैश्चापि यशस्विनी स्तुतिभिः च अनुरूपाभिः आनर्च्य आयतलोचना ज्वलनं समुपादाय ब्राह्मणेन महात्मना हावयामास विधिना राममङ्गलकारणात् घृतं श्वेतानि माल्यानि समिदश्चैव सर्षपान् उपसम्पादयामास कौसल्या परमाङ्गना उपाध्यायः स विधिना हुत्वा शान्तिम् अनामयं हुतहव्य अवशेषेण बाह्यं बलिम् अकल्पयत् मधुदधि अक्षतघृतैः स्वस्ति वाच्यं द्विधान् ततः वाचयामास रामस्य वने स्वस्ति अयनक्रिया ततः तस्मै द्विजेन्द्राय राममाता यशस्विनी दक्षिणां प्रददौ काम्यां राघवं च इदमब्रवीत् यन्मङ्गलं सहस्राक्षे सर्वदेव नमस्कृते वृत्रनाशे समभवत् तत्ते भवतु मङ्गलं यन्मङ्गलं सुपर्णस्य विनता कल्पयत्पुरा अमृतं प्रार्थयानस्य तत्ते भवतु मङ्गलम् अमृत उत्पादने दैत्यान् घ्नतः वज्रधरस्य यत् अदितिः मङ्गलं प्रादा तत्ते भवतु मङ्गलं त्रिविक्रमान् प्रक्रमतो विष्णोः अतुलतेजसः यदासीत् मङ्गलं राम तत्ते भवतु मङ्गलं ऋषयः सागराः द्वीपाः वेदा लोकादिशश्च ते मङ्गलानि महाभागो दिशन्तु शुभमङ्गलम् इति पुत्रस्य शेषश्च कृत्वा शिरसि भामिनी गन्धैश्चापि समालभ्य रामम् आयतलोचना औषधीं च सुसिद्धार्थां विशल्यकरणीं शुभां चकार रक्षां कौसल्यां मन्त्रैः अभिजजाप च उवाच अपि प्रकृष्टा इव सा दुःखवशवर्तिनी वाङ्मात्रेण न भावेन वाचा सज्जमानया आनम्य मूर्ध्नि च आग्राय परिसृज्य यशस्विनी अवदत्पुत्रमिष्टार्थः गच्छ राम यथा सुखम् अरोगं सिद्धार्थम् अयोध्यां आगतं पश्यामि त्वां सुखं वत्स सन्दितं राजवत्मसु प्रनष्टदुःखसङ्कल्प हर्षविद्योतित आनना द्रक्ष्यामि त्वां वनात् प्राप्तं पूर्णचन्द्रमिव उदितं भद्रासनगतं राम वनवासात् इह आगतं द्रक्ष्यामि च पुनः त्वां तु तीर्णवन्तं पितुः वचः मङ्गलैः उपसम्पन्नः वनवासात् इह आगतः बद्ध्वाश्च मम नित्यं त्वं कामान् संवर्ध याहि भोः मयार्चिता देवगणाः शिवादयः महर्षयः भूतगणाः सुर उरगाः अभिप्राय तस्य वनं चिरायते हितानि काङ्क्षन्तु दिशश्च राघव अतीव च अष्टुप्रतिपूर्णलोचना समाप्य च स्वस्ति अयनं यथाविधि प्रदक्षिणं चापि चकार राघवं पुनः पुनश्चापि निरीक्ष्य सस्वजे तया हि देव्या च कृतप्रदक्षिणः निपीड्य मातुश्चरणौ पुनः पुनः जगाम सीतानिलयं महायशाः स राघवः
प्रज्वलितः तया श्रिया। इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे पञ्चविंशः सर्गः। सीतारामाभ्यां नमः। षड्विंशः सर्गः। अभिवाद्य तु कौसल्यां रामः सम्प्रस्थितो वनं कृतस्वस्त्ययनः मात्रा धर्मिष्ठे वर्त्मनि स्थितः विराजयन् राजसुतः राजमार्गं नरैः वृतं हृदयानि आममन्थेव जनस्य गुणवत्तया वैदेही चापि तत्सर्वं न शुश्राव तपस्विनी तदेव हृदि तस्याश्च यौवराज्य अभिषेचनं देवकार्यं स्म सा कृत्वा कृतज्ञा कृष्टचेतना अभिज्ञा राजधर्माणां राजपुत्री प्रतीक्षति प्रविवेशत रामः तु स्ववेश्म सुविभूषितं प्रकृष्टजनसम्पूर्णं ह्रिया किञ्चित् अवामुखः अथ सीता समुत्पत्य वेपमाना च तं पतिम् अपश्यन् शोकसन्तप्तं चिन्ता व्याकुलित इन्द्रियं तां दृष्ट्वा स हि धर्मात्मा न शशाक मनोगतं तं शोकं राघवः सोढुं ततो विवृत्ततां गतः विवर्णवदनं दृष्ट्वा तं प्रस्विन्नम् अमर्शनम् आह दुःख अभिसन्तप्ता किम् इदानीम् इदं प्रभो अद्य बार्हस्पतः श्रीमान् युक्तः पुष्येन राघव प्रोच्यते ब्राह्मणैः प्राज्ञैः केन त्वमसि दुर्मना न ते शतः शलाकेन जनपेन निभेन च आवृतं वदनं वल्गु छत्रेण अभिविराजते व्यजनाभ्यां च मुख्याभ्यां शतपत्रनिवेक्षणा चन्द्रहंसप्रकाशाभ्यां वीज्यतेन तव आननं वाग्मिनः वन्दिनश्चापि प्रकृष्टाः त्वां नरषभ स्तुवन्तः नाद्य दृश्यन्ते मङ्गलैः सूतमागताः न ते क्षौद्रं च दधी च ब्राह्मणाः वेदपारगाः मूर्ध्नि मूर्धाभिषक्तस्य ददति स्म विधानतः न त्वां प्रकृतयः सर्वाः श्रेणीमुख्याश्च भूषिताः अनुव्रजितुम् इच्छन्ति पौरजानपदाः तथा चतुर्भिः वेगसम्पन्नैः हयैः काञ्चनभूषणैः मुख्यः पुष्परतः युक्तः किं न गच्छति ते अग्रतः न हस्ति च अग्रतः श्रीमान् सर्वलक्षणपूजितः प्रयाणे लक्ष्यते वीर कृष्णमेघ गिरिप्रभः न च काञ्चन चित्रं ते पश्यामि प्रियदर्शन भद्रासनं पुरस्कृत्य यान्तं वीर पुरस्सरम् अभिषेकः यदा सज्जः किम् इदानीम् इदं तव अपूर्वः मुखवर्णश्च न प्रहर्षश्च लक्ष्यते इतीव विलपन्तीं तां प्रोवाच रघुनन्दनः सीते तत्र भवान् स्थातः प्रव्राजयति मां वनं कुले महति सम्भूते धर्मके धर्मचारिणी शृणु जानकी येन इदं क्रमेण अद्यागतं मम राज्ञा सत्यप्रतिज्ञेन पित्रा दशरथेन वै कैकेय्यै मम मात्रे तु पुरा दत्तौ महावरौ तया अद्य मम सज्जे अस्मिन् अभिषेके नृप उद्यते प्रचोदितः स समयः धर्मेण प्रतिनिर्जितः 14 वर्षाणि वस्तव्यं दण्डके मया पित्रा मे भरतश्चापि यौवराज्ये नियोजितः सो अहं त्वाम् आगतः द्रष्टुं प्रस्थितः विजनं वनं भरतस्य समीपे ते न अहं कथ्यः कदाचन युक्ताः हि पुरुषाः न सहन्ते परस्तवं तस्मात् न ते गुणाः कथ्या भरतस्य अग्रतो मम अहं तेन अनुवक्तव्यः विशेषेण कदाचन अनुकूलतया शक्यं समीपे तस्य वर्तितुं तस्मै दत्तं नृपतिना यौवराज्यं सनातनं न प्रसाद्यः त्वया विसीते नृपतिश्च विशेषतः अहं चापि प्रतिज्ञां तां गुरोः सम् अनुपालयन् वनम् अद्यैव यास्यामि स्त्री भव मनस्विनी याते च मयि कल्याणी वनं मुनिनिवेशितं व्रत उपवासपरया भवितव्यं त्वया अनगे कल्यम् उत्थाय देवानां कृत्वा पूजं यथाविधि वन्दितव्यः दशरथः पिता मम जनेश्वरः माता च मम कौसल्या वृद्धा सन्तापकर्षिता धर्ममेव अग्रतः कृत्वा त्वत्तः सम्मानमर्हति वन्दितव्याश्च ते नित्यं याः शेषा मम मातरः स्नेहप्रणयसम्भोगैः समाहि मम मातरः भ्रातृपुत्रसमौ चापि द्रष्टव्यौ च विशेषतः त्वया भरतशत्रुघ्नौ प्राणैः प्रियतरौ मम विप्रियं च न कर्तव्यं भरतस्य कदाचन स हि राजा च वैदेही देशस्य च कुलस्य च आराधिता हि शीलेन प्रयत्नैश्च उपसेविताः राजानः सम्प्रसीदन्ति प्रकुप्यन्ति विपर्यये औरस्यान् अपि पुत्रान् हि त्यजन्ति अहितकारिणः
समर्थान् सम्प्रगृह्णन्ति जनानपि नराधिपाः। सा त्वं वस इह कल्याणी राज्ञः समनुवर्तिनी भरतस्य रथा धर्मे सत्यव्रतपरायणा। अहं गमिष्यामि महावनं प्रिये त्वया हि वत्सव्यम् इह एव भामिनि यथा व्यलीकं कुरुषेण कस्यचित् तथा त्वया कार्यमिदं वचो मम। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 26 सर्गः। सीतारामाभ्यां नमः। 27 सर्गः। एवमुक्ता तु वैदेही प्रियार्हा प्रियवादिनी प्रणयात् एव संक्रुद्धा भर्तारमिदमब्रवीत् किमिदं भाषसे राम वाक्यं लघुतया ध्रुवं त्वया यदपहास्यं मे श्रुत्वा नरवरोत्तम वीराणां राजपुत्राणां शस्त्रास्त्रविदुषां नृप अनर्हम् अयशस्यं च न श्रोतव्यं त्वया ईरितम् आर्यपुत्र पिता माता भ्राता पुत्रः तथा स्नुषा स्वानि पुण्यानि भुञ्जानाः स्वं स्वं भाग्यम् उपासते भर्तुः भाग्यं तु नारी एका प्राप्नोति पुरुषर्षभ अतश्चैव अहम् आदिष्टा वने वस्तव्यम् इति अपि न पिता न आत्मजः वा आत्मा न माता न सखी जनः इह प्रेत्य च नारीणां पतिः एकः गतिः सदा यदि त्वं प्रस्थितः दुर्गं वनम् अद्य एव राघव अग्रतः ते गमिष्यामि मृद्नन्ति कुशकण्टकान् ईष्यां रोषं बहिष्कृत्य भुक्तशेषम् इव उदकं नय मां वीरविस्रब्धः पापं मयि न विद्यते। प्रासाद अग्रे विमानैः वा वैहायस गतेन वा सर्व अवस्थागता भर्तुः पादच्छाया शिष्यते अनुशिष्टास्मि मात्रा च पित्रा च विविध आश्रयं नास्मि सम्प्रति वक्तव्या वर्तितव्यं यथा मया अहं दुर्गं गमिष्यामि वनं पुरुषवर्जितं नानामृगगणाकीर्णं शार्दूलगणसेवितं सुखं वने निवत्स्यामि यथैव भवने पितुः अचिन्तयन्ति त्रिलोकान् चिन्तयन्ति पतिव्रतं शुश्रूषमाणा ते नित्यं नियता ब्रह्मचारिणी सह रंसे त्वया वीर वनेषु मधुगन्धिषु त्वं हि कर्तुं वने शक्तः राम सम्परिपालनम् अन्यस्यापि जनस्य इह किं पुनर्मम मानध सा अहं त्वया गमिष्यामि वनम् अद्य न संशयः न अहं शक्या महाभागा निवर्तयितुमुद्यता फलमूल अशना नित्यं भविष्यामि न संशयः न ते दुःखं करिष्यामि निवसन्ति त्वया सदा अग्रतस्थे गमिष्यामि बोक्ष्ये भुक्तवती त्वयि इच्छामि परतः शैलान् पल्वलानि सरांसि च द्रष्टुं सर्वत्र निर्भीता त्वया नाथेन धीमता हंसकारण्डवाकीर्णा पद्मिनीः साधुपुष्पिताः इच्छेयं सुखिनी द्रष्टुं त्वया वीरेण संगता अभिषेकं करिष्यामि तासु नित्यम् अनुवृता सह त्वया विशालाक्ष रंस्ये परमनन्दिनी एवं वर्षसहस्राणि शतं वापि त्वया सह व्यतिक्रमं न वेत्स्यामि स्वर्गोऽपि हि न मेर्बतः स्वर्गे अपि च विना वासः भविता यदि राघव त्वया विना नरव्याघ्र न अहं तदभिरोचये अहं गमिष्यामि वनं सुदुर्गमं मृगायुतं वानरवारणैश्च वने निवस्यामि यदा पितुर्गृहे तवैव पादौ उपगृह्य सम्मता अनन्यभावाम् अनुरक्तचेतसं त्वया वियुक्तां मरणाय निश्चितां नयस्व मां साधु कुरुष्व याचनां न अथो मया ते गुरुता भविष्यति तदा ब्रुवाणाम् अपि धर्मवत्सलां न च अस्मान् सीतां नृवरः निनीष्यति उवाच चयेनां बहुसन्निवर्तने वने निवासस्य च दुःखितां प्रति। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 27 सर्गः। सीतारामाभ्यां नमः। 28 सर्गः। स एवं ब्रुवतीं सीतां धर्मज्ञां धर्मवत्सलः न नेतुं कुरुते बुद्धिं वने दुःखानि चिन्तयन् सान्त्वयित्वा ततस्तां तु बाष्पदूषितलोचनां निवर्तनार्थे धर्मात्मा वाक्यमेतदुवाचः सीते महाकुलीनासि धर्मे च निरता सदा इह आचरस्व धर्मं त्वं यथा मे मनसः सुखं सीते यथा त्वां वक्ष्यामि तथा कार्यं त्वया अबले वने दोषा हि बहवः वसतः तान् विबोध मे सीते विमुच्यतां येषा वनवासकृतामतिः बहुदोषं हि कान्तारं वनमिति अभिधीयते हितबुद्ध्या खलु वचः मया एतद् अभिधीयते सदा सुखं न जानामि सुखमे दुःखमेव सदा वनं गिरिनिर्जरसम्भूता गिरिनिर्दरिवासिनां
सिंहानां निनदा दुःखाः श्रोतुं दुःखमथोवनं क्रीडमानाश्च विस्रब्धा मत्ताः शून्ये तथा मृगाः दृष्ट्वा सामभिः वर्तन्ते सीते दुःखमथोवनं सग्रहाः सरितश्चैव पङ्कवती अस्तु दुस्तराः मत्तैः अपि गजैः नित्यम् अतो दुःखतरं वनं लताकण्टकसङ्कीर्णाः कृकवाकूपनादिताः निरपाश्च सुदुःखाश्च मार्गा दुःखम् अथोवनं सुप्यते वर्णशय्यासु स्वयं भग्नासु भूतले रात्रिषु श्रवखिन्नेन तस्मात् दुःखमतोवनम् अहोरात्रं च सन्तोषः कर्तव्यः नियतात्मना फलैः वृक्ष अवपतितैः सीते दुःखमतोवनम् उपवासश्च कर्तव्यः यथा प्राणेन मैथिली जटाभारश्च कर्तव्यः वल्कल अम्बरधारणम् देवानां पितॄणां च कर्तव्यं विधिपूर्वकं प्राप्तानाम् अतिथीनां च नित्यशः प्रतिपूजनं कार्यः त्रि अभिषेकश्च काले काले च नित्यशः चरतां नियमेन एव तस्मात् दुःखतरं वनम् उपहारश्च कर्तव्यः कुसुमैः स्वयमाहृतैः आर्षेण विधिना वै भेद्यां सीते दुःखमतो वनं यथा आलब्धेन कर्तव्यः सन्तोषः तेन मैथिली यथा आहारैः वनचरैः सीते दुःखमतो वनम् अतीव वातः तिमिरं बुभुक्षा च अतिनित्यशः भयानि च महान्ति अत्र ततो दुःखतरं वनं सरीसृपाश्च बहवः बहुरूपाश्च वामिनी चरन्ति पतिते दर्पा ततो दुःखतरं वनं नदीनिलयनाः सर्पाः नदीकुटिलगामिनः तिष्ठन्ति आवृत्य पन्थानम् अतो दुःखतरं वनं पतङ्गाः वृश्चिकाः कीटाः दंशाश्च मशकैः सह बाधन्ते नित्यम् अबले सर्वं दुःखमतो वनं ध्रुमाकण्टकिनश्चैव कुशाः काशाश्च वामिनी वने व्याकुलशाखाग्राः तेन दुःखमतो वनं कायक्लेशाश्च बहवः भयानि विविधानि च अरण्यवासे वसतः दुःखमेव सदा वनं क्रोधलोभौ विमोक्तव्यौ कर्तव्य तपसे मतिः न भेतव्यं च भेतव्ये दुःखं नित्यम् अथो वनं तदलं ते वनं गत्वा क्षेमं न हि वनं तव विमृश्यन्निव पश्यामि बृहद् बहुदोषकरं वनं तु नेतुं न कृतामतिः यदा बभूव रामेण तदा महात्मना न तस्य सीतावचनं चकारतं ततो अब्रवीत् रामम् इदं सुदुःखिता इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 28 सर्गः सीतारामाभ्यां नमः 39 सर्गः एतत्तु वचनं श्रुत्वा सीता रामस्य दुःखिता प्रसक्ता अश्रुमुखी मन्दम् इदं वचनम् अब्रवीत् ये त्वया कीर्तिता दोषा वने वस्तव्यतां प्रति गुणानि इत्येव तान् विद्धि तव स्नेहपुरस्कृता मृगाः सिंहाः गजाश्चैव शार्दूलाः शरभाः तथा चमराः सुमराश्चैव ये च अन्ये वनचारिणः अदृष्टपूर्वरूपत्वात् सर्वे ते तव राघव रूपं दृष्ट्वा अपसर्पेयुः तव सर्वे हि बिभ्यति त्वया च सह गन्तव्यं मया गुरुजन आज्ञया त्वद्वियोगेन मे राम त्यक्तव्यम् इह जीवितं न हि मां त्वत्समीपस्थाम् अपि शक्रः अपि राघव सुराणामीश्वरः शक्तः प्रदर्शयितुम् ओजसा पतिहीना तु या नारी न सा शक्ष्यति जीवितुं कामम् एवं विधं राम त्वया मम निदर्शितम् अथापि च महाप्राज्ञा ब्राह्मणानां मया श्रुतं पुरा पितृगृहे सत्यं वस्तव्यं किल मे वने लक्षणिभ्यः द्विषादिभ्यः श्रुत्वा अहं वचनं गृहे वनवासकृत उत्साहः नित्यमेव महाबल आदेशः वनवासस्य प्राप्तव्यः च मया किल सा त्वया सह भर्त्रा अहं यास्यामि प्रिय न अन्यथा कृत आदेशा भविष्यामि गमिष्यामि त्वया सह कालश्च अयं समुत्पन्नः सत्यवान् भवतु द्विजः वनवासे हि जानामि दुःखानि बहुधा किल प्राप्यन्ते नियतं वीर पुरुषैः अकृतात्मभिः कन्यया च पितुर्गेहे वनवासः श्रुतो मया विच्छिन्याः श्रमवृत्तायाः मम मातुः इह अग्रतः प्रसादितश्च वैपूर्वं त्वं मे बहुतितं प्रभो गमनं वनवासस्य काङ्क्षितं हि सह त्वया कृतक्षणा अहं भद्रं ते गमनं प्रति राघव वनवासस्य शूरस्य मम चर्या हि रोचते शुद्धात्मन् प्रेमभावात् हि भविष्यामि विकल्मषा भर्तारमनुगच्छन्ति भर्ता हि परदैवतं प्रेत्यभावे हि कल्याणः सङ्गमः मे सदा त्वया श्रुतिर्हि
श्रूयते पुण्या ब्राह्मणानां यशस्विनाम् इह लोके च पितृभिः या स्त्री यस्य महाबल अद्भिः दत्ता स्वधर्मेण प्रेत्यभावे अपि तस्य सा एवम् अस्मात् स्वकां नारीं सुवृत्तां हि पतिव्रतां न अभिरोचयसे नेतुं त्वं मां खेन इह हेतुना भक्तां पतिव्रतां दीनां मां समां सुखदुःखयोः नेतुमर्हसि काकुत्स्थ समान सुखदुःखिनीं यदि मां दुःखितां एवं वनं नेतुं न च इच्छसि विषम् अग्निं जलं वा अहम् आस्थास्ये मृत्युकारणात् एवं बहुविधं तं सा याचते गमनं प्रति न अनुमेने महाबाहुः तां नेतुं विजनं वनम् एवमुक्ता तु सा चिन्ता मैथिली समुपागता स्नापयन्तीव गाम् उष्णैः अश्रुभिः नयनच्युतैः चिन्तयन्तीं तदा तां तु निवर्तयितुम् आत्मवान् क्रोधाविष्टां तु वैदेहीं काकुत्स्थः बहु असान्त्वयत् इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 39 सर्गः सीतारामाभ्यां नमः 30 सर्गः सान्त्व्यमाना तु रामेण मैथिली जनकात्मजा वनवासनिमित्तार्थं भर्तारमिदमब्रवीत् सा तम् उत्तमसंविघ्ना सीता विपुलवक्षसं प्रणयाच्च अभिमानाच्च परिचिक्षेप राघवं किं त्वाम् अन्यतः वैदेहः पिता मे मैथिलाधिपः रामजामातरं प्राप्य स्त्रियं पुरुषविग्रहम् अनृतं बत लोको अयम् अज्ञानात् यदि गच्छति तेजो नास्ति परं रामे तपति इव दिवाकरे किं हि कृत्वा विषण्णः त्वं कुतो वा भयमस्ति ते यत् परित्यक्तु कामः त्वं माम् अनन्यपरायणां द्युमत्सेनसुतं वीरं सत्यवन्तम् अनुव्रतां सावित्रीमिव मां विद्धि त्वम् आत्मवर्षवर्तिनी न तु अहं मनसा तु अन्यं द्रष्टास्मि त्वद्धृते अनघ त्वया राघव गच्छेयं यथा अन्याकुलपांसिनी स्वयं तु भार्यां कौमारीं चिरम् अद्युषितां सतीं शैलूष इव मां राम परेभ्यः दातुमिच्छसि यस्य पत्यं चराम् आत्थ यस्य च अर्थे अवरुध्यसे त्वं तस्य भववश्यश्च विधेयश्च सदा अनघ स माम् अनादाय वनं न त्वं प्रस्थितुम् अर्हसि तपो वा यदि वारण्यं स्वर्गो वा स्यात् त्वया सह न चेमे भविता तत्र कश्चित् पतिपरिश्रमः पृष्ठः तव गच्छन्त्या विहारशयनेषु इव कुशकाश शर ईशिका ये च कण्टकिनः द्रुमाः तुलाजिन समस्पर्शाः मार्गे मम सह त्वया महावातसमुद्भूतं यन्माम् अवकरिष्यति रजः रमण तन्मन्ये परार्घ्यम् इव चन्दनं शाद्वलेषु यदा शिष्ये वनान्तवनगोचरा कुतास्तरणयुक्तेषु किं स्यात् सुखतरं ततः पत्रं मूलं फलं यत्तु अल्पं वा यदि वा बहु दास्यसे स्वयमाहृत्य तन्मे अमृतरसोपमं न मातुः न पितुः तत्र स्मरिष्यामि न वैश्मनः अर्थवानी उपभुञ्जाना पुष्पाणि च फलानि च न च तत्र ततः किञ्चित् द्रष्टुमर्हसि विप्रियं मत्कृते न च ते शोकः न भविष्यामि दुर्भरा यस्त्वया सह च स्वर्गः निरयः यस्त्वया विना इति जानन् परां प्रीतिं गच्छ राम मया सह अथ मामेवम् अव्यग्रां वनं नैव नैष्यसे विषम् अद्य एव वास्यामि मां वशं द्विषतां गमं पश्चादपि हि दुःखेन मम नैवास्ति जीवितम् उज्जितायाः त्वया नाथ तदैव मरणं वरम् इमं हि सहितुं शोकं मुहूर्तमपि न उत्सहे किं पुनर्दश वर्षाणि त्रीणि च एकं च दुःखिता इति सा शोकसन्तप्ता विलप्य करुणं बहु चुक्रोश पतिम् आयस्था भृशम् आलिङ्ग्य सस्वरं सा विद्या बहुभिः वाक्यैः दिग्धैः इव गजाङ्गना चिरं सन्नियतं बाष्पं मुमोच अग्निम् इव अरणिः तस्याः स्फटिकसङ्काशं वारी सन्तापसम्भवं नेत्राभ्यां परिशुश्राव पङ्कजाभ्याम् इव उदकं तत्सित अमलचन्द्राभं मुखम् आयतलोचनं पर्यशुष्यत बाष्पेन जल उद्धृतम् इव अम्बुजम् तां परिष्वज बाहुभ्यां विसञ्ज्ञाम् इव दुःखिताम् उवाच वचनं रामः
विश्वासयन् तदा न देवी बत दुःखेन स्वर्गम् अभिरोचये न हि मे अस्ति भयं किञ्चित् स्वयंभोः इव सर्वतः तव सर्वम् अभिप्रायम् अविज्ञाय शुभानने वासं न रोचये अरण्ये शक्तिमान् अपि रक्षणे यत् सृष्टासि मया सार्धं वनवासाय मैथिली न विहातुं मया शक्या प्रीतिः आत्मवता यथा धर्मस्तु गजनासोरु सद्भिः आचरितः पुरा तं च अहम् अनुवर्तिष्ये यदा सूर्यं सुवर्चला न खलु अहं न गच्छेयं वनं जनकनन्दिनी वचनं तन्नयति मां पितुः सत्य उपबृंहितं एष धर्मश्च शुश्रोणि पितुः मातुश्च वश्यता आज्ञा च अहं व्यतिक्रम्य न अहं जीवितुमुत्सहे अस्वाधीनं कथं दैवं प्रकारैः अभिराध्यते स्व अधीनं सम् अतिक्रम्य मातरं पितरं गुरुं यत्र त्रयो लोकाः पवित्रं तत्समं भुवि न अन्यदस्ति शुभ अपाङ्गे तेन इदम् अभिराध्यते न सत्यं दानमानौ वा यज्ञः वापि आप्तदक्षिणाः तथा बलकराः सीते यथा सेवा पितुर्मता स्वर्गः धनं वा धान्यं वा विद्या पुत्राः सुखानि च गुरुवृत्ति अनुरोधेन न किञ्चिदपि दुर्लभं देवगन्धर्वगोलोकान् ब्रह्मलोकान् तथा अपरान् प्राप्नुवन्ति महात्मानः माता पितृपरायणाः स मां पिता यथा शास्त्री सत्यधर्मपथे स्थितः तथा वर्तितुमिच्छामि स हि धर्मः सनातनः मम सन्नामतिः सीते नेतुं त्वां दण्डकावनं वसिष्यामि इति सा त्वं माम् अनुयातुं सुनिश्चिता सा हि दिष्टा अनवद्यांगी वनाय मदिरक्षणे अनुगच्छ स्वमां भीरु सह धर्मचरी भव सर्वथा सदृशं सीते मम स्वस्य कुलस्य च व्यवसायम् अनुक्रान्ता कान्ते त्वम् अतिशोभनम् आरभस्व शुभश्रोणि वनवासक्षमाः क्रियाः न इदानीं त्वधृते सीते स्वर्गोऽपि मम रोचते ब्राह्मणेभ्यश्च रत्नानि भिक्षुकेभ्यश्च भोजनं देहि च आशंसमानेभ्यः संत्वरस्व च माचिरं भूषणानि महार्हाणि वरवस्त्राणि यानि च रमणीयाश्च ये केचित् क्रीडार्थाः च अपि उपस्कराः शयनीयानि यानानि मम च अन्यानि यानि च देहि भृत्यवर्गस्य ब्राह्मणानाम् अनन्तरम् अनुकूलं तु सा भर्तुः ज्ञात्वा गमनम् आत्मनः क्षिप्रं प्रमुदिता देवी दातुमेव प्रचक्रमे ततः प्रहृष्टा प्रतिपूर्णमानसा यशस्विनी भर्तुः अवेक्ष्य भाषितं धनानि रत्नानि च दातुमङ्गना प्रचक्रमे धर्मभृतां मनस्विनी इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 31 सर्गः सीतारामाभ्यां नमः।